ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರ ನನ್ನ ಹೆಸರು ಅಭಿನವ್ ವಿ ಜೋಶಿ ನಮಸ್ಕಾರ ನನ್ನ ಹೆಸರು ಪನವ್ ವಿ ಕುಲ್ಕರ್ಣಿ ಈಗ ನಾವಿಬ್ಬರು ಸೇರಿ ಗಣೇಶ ಗಣೇಶವನ್ನು ಪಠನೆ ಮಾಡುತ್ತೇವೆ ತಪ್ಪಿದ್ದಲ್ಲಿ ಕ್ಷಮೆ ಇರಲಿ ಓದ್ರೇಶ್ವಾ ಭದ್ರಂ ಪಶೇ ಮಾತ್ರ ष्टो विषेम विषेमदेवैतञदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्षोऽष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु ॐ शान्तिः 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 ॐ नमस्ते गणपतये त्वमेवम् प्रत्यक्षम् दमसि त्वमेव केवलम् कर्तासि त्वमेव केवलम् धर्तासि त्वमेव केवलम् धर्तासि त्वमेव सर्वम् गल्विदम् ब्रह्मासि त्वम् साक्षादात्मासि नित्यम् ऋतम् अस्मि सत्यमस्मि अव त्वम् माम् अवभक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानोचानमवशिष्यम् अवा अवपश्चात्तात् अवपुरस्तात् अवोतरात्तात् अवधक्षिणात्तात् अवचूर्धात्तात् अवाधरात्तात् अवा अवा सर्वतो मा पाहि पाहि समन्तात् त्वम् पाङ्मयस्त्वम् चिन्मयः त्वानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाशीलियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं त्वत्तो जायते सर्वं जगदिदं त्वत्प्रस्तिष्ठति सर्वं जगदिदं त्वय्यमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो <laughs> नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रय त्रयातीतः त्वम् कालत्रयातीतः त्वम् मूलाधारस्थसितोऽसि नित्यम् त्वम् शक्तित्रयात्मकः योगिनो ध्यायन्ति नित्यम् त्वम् ब्रह्मा त्वम् विष्णुस्त्वम् रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वम् वायुस्त्वम् सूर्यस्त्वम् चन्दस्त्वम् ब्रह्मभोर्भुवस्वरोम् गणादीन् मुरुमुच्चार्यवर्णादीम् सदनन्दनम् अनुस्वारः परतरः अर्धेतुरसितम् तारेणरुद्धम् एतत्तव मनःस्वरूपम् अकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार्शान्त्यरूपम् विन्दुरुत्तररूपम् नाथसन्धानम् सगुहिता सन्धिः शैषा गणेशविद्या गणकऋषिः ऋचर्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दरन्ति प्रचोदयात एकदन्तम् च तरहस्तम् पाशमम् कुशधारिणम् रदम् च वरदम् हस्ते बिभ्राणम् मूषकध्वजम् रक्तम् लम्बोदरम् शूर्पकर्णकम् रक्तवाससम् रक्तगन्धानुलिप्ताङ्गम् रक्तपुष्पैश्च पूजितम् भक्तानुकम्पितम् देवम् जगत्कारणमच्युतम् आविर्भूतम् च प्रकृतेः पुषातरम् एवम् ज्यायतियो नितरम् सयोगियो इरामरः नमो राजपते नमो गणपते नो प्रवृतपते एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरवन्दमुहूर्तये नमः